देवं बालगजाननम् ओं देवं बालगजाननम् वं धनं देदीप्यमानम् फलं नादं राजसुदर्शनं नरसरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासमदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा श्रीयकान्ताय कल्याणधीरधीर्दिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसदगे शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सरं ओम औम ऐं क्लीं सौः ओम ऐं आं ॐ ह्वां ग्लुं क्षं भगवद्भागवती सरस्वती देवी नमस्कार ओम श्रीं ह्रीं क्लीं ऐं ह्रीं नाम स्वां सं शरणोभा ओम श्रीं ह्रीं क्लीं ऐं ह्रीं नाम स्वां सं शरणोभा ओम श्रीं ह्रीं क्लीं ऐं ह्रीं नाम स्वां सं शरणोभा ओम रक्षमां शरणे राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा सर्वबाधा प्रशमनं त्रैलोक्यखिलेश्वरी एवमेव तया कार्यम् अस्मद्वैरिविनाशनं करोतु स्नानः शुभेति स्त्री शुभेति श्री शुभानत्राणिकेन्तापदः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसदगे शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु ऋतुरूपेभ्यः आपदां कर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ओम आपदां श्रीं ह्रीं क्लीं ख्यात श्रीरामदूतः पवनदुर्मिङ्गाट्टः सीता शोकाभर्ता दशमुखविजय लक्ष्मण प्राणदाता अनेता जुषता त्रैलोक्यधीरंघ्रेलच्युतो वीरश्रीमान् हनुमान् मम सर्वदिशितितं कार्यसिद्धिं तिद्यात् नमोऽस्तु सर्वेभ्यो नमः एके च पृथ्वीमनो ये अन्तरिक्षे एदिविदेभ्यो सर्वेभ्यो नमः वैशाखमासकृष्णायां दशम्यां मधवासरे पूर्वाभद्रप्रभूतायां मङ्गलं त्रीणुदेवञ्चारणाय भीमाय कालनेवराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह